काम शुरू होगा वहां। एक है गुरु, चल नहीं आगत गुरु तस्य प्रवचन भवति। प्रवचन समय प्रवचनार्थ माता पिता एक लघु पुत्र है त्रय गच्छति। गुरु सम्यक उपन्यासं करोति। अस्मिन् दिने उपन्यासं समये गुरुः उक्तवान् ध्यानं करोति चेत् बहु सम्यक् भवति, यत् असाध्यं तत् साध्यं भवति, मनोबलं भवति इति ध्यानस्य विषये बहु विषयान् उक्तवान्। अनन्तरम् एकं ध्यानं भवति चेत् तस्य गुरोः समीपे गन्तव्यं, गुरुः एकं मन्त्र उपदेशं करोति, मंत्र उपदेशं स्वीकृत्य यदा तस्य उच्चारणं करोति मनसि ध्यानं करोति ध्यानं बलं भवति इति सः उक्तवान्। अस्तु, प्रवचनं समाप्तं, सर्वे गृहम् आगतवान्। द्वितीयदिने पिता कार्याय निमित्तं बहिः गतवान्, सः गृहं न आगतवान्। माता गृहकार्यं सा अपि न आगतवती, समीपे अस्ति अतः पुत्रं प्रेषितवती भवान् गच्छतु, तस्य इच्छा अस्ति। सः अपि दत्वा उपविष्टवान्। बहु सम्यक् तस्य मनसि बहु आदरः आगतः, एक इच्छा आगतः। सः तत्र पृष्टवान् बालकः, गुरुः कुत्र वसति? अत्र उक्तं गुरुः अत्र एव प्रकोष्ठः अस्ति मठे, तत्रैव वासं करोति, अहं गुरुं द्रष्टुम् इच्छामि इति सः बालकः उक्तवान्। तिष्ठतु, गुरुः गतवान् तस्य प्रकोष्ठं, तस्य सेवकः भवति किल, सः गुरोः समीपं गत्वा उक्तवान् एकः लघु बालकः भवन्तं द्रष्टुम् इच्छति, अत्र तिष्ठति अनन्तरं नेष्यति। अतः बालकम् उक्तवान् भवान् ततः अत्र आगच्छतु, स्वयम् उक्तवान् गुरुः बालकं, भवान् ततः अत्र आगच्छतु। बालकः बहु भव्यभावेन गुरोः समीपं गच्छति। यदा गुरोः समीपं गच्छति तदा किं किं गुरोः एका दूरवाणी आगता, तदा गुरुः वदति इतः तत्र गच्छतु। दूरवाणी भवति चेत् गुरु किमर्थं बालकः समीपे, इतः तत्र गच्छतु इति उक्तवान्। इदानीं बालकः दूरं गच्छति, दूरवाणी समाप्ता, गुरुः ततः अत्र आगच्छतु, अत्र आगच्छतु, पुनः ट्विन् ट्विन् शब्दः दूरवाणी, इतः तत्र गच्छतु, इतः तत्र गच्छतु। अनन्तरं दूरवाणी मध्ये किमपि एकः मुख्यविषयः अस्ति, भवान् शीघ्रम् आगच्छतु इति उक्तवान् स्यात्, अतः गुरुः गतवान्। इदानीं एकः शिष्यः अस्ति किल, सः बालकः शिष्यं पृष्टवान्, गुरोः उपदेशार्थम् अहम् आगतवान्, गुरुः न गुरुः गतवान् उपदेशः तु अभवत् इति उक्तवान्। शिष्यः किम् उक्तवान्? मम भवतः उपदेशः अभवत्, इदानीं गच्छतु, मम उपदेशः अभवत् वा? अभवत् इति उक्तवान् बालकः गतवान्। अग्रिमदिने इदानीं प्रवचनं समाप्तं, बालकः किं चिन्तितवान्? इतः तत्र गच्छतु, ततः अत्र आगच्छतु एव मम उपदेशः, ज्ञानं कर्तुम् इच्छति किल, अतः बालकः उपदेशार्थम् आगतवान्। अतः उपदेशः अभवत् इति सः हास्यरीत्या उक्तवान्, किन्तु बालकः चिन्तितवान् इतः तत्र गच्छतु, ततः अत्र आगच्छतु मम उपदेशः, मन्त्रोपदेशः। सः किं करोति? सायङ्काले मातरं वदति, अहं क्रीडाङ्गणं गच्छामि। अस्तु, बालकः क्रीडां गच्छतु। क्रीडाङ्गणे एका शिला अस्ति, शिलायाः पुरतः उपविशति। अनन्तरं गुरुः उक्तवान् किल, नेत्र निमील्य साक्षात् उपविश्य ईदृशं सर्वं कृत्वा ध्यानं करणीयं, सः सर्वं कृत्वा इतः तत्र गच्छतु, ततः अत्र आगच्छति, इतः तत्र गच्छतु, तत्र प्रतिदिनं करोति, पञ्च षड् दिनानि अभवन्,
माता एषः उक्तो गच्छति अहं क्रीडां गच्छामि अहं ध्यानं करोमि एकदिनं पतिः आगतवान् पतिः पृष्टवान् बालकः कुत्र अस्ति अरे बालकः प्रतिदिनं सायङ्कालं ध्यानं करोमि इति क्रीडाङ्गणं गच्छति अतः किं करोति अहं न जानामि भवान् गत्वा पश्यतु पिता तत्र गतवान् पश्यति एकः शिला तत्र गच्छति अत्र आगच्छति तत्र गच्छति अत्र आगच्छति शिला इतस्ततः गच्छति कारणं किम् एतस्य बालकस्य मनसि ध्यानं करोमि ध्यानबलं भवति इति कारणात् अतः इतः तत्र गच्छतु तथा अत्र आगच्छतु शिलाखण्डः इतस्ततः भ्रमणं करोति तर्हि पिता दृष्टवान् पितुः अपि एतत् एतत् कथं सर्वं भवान् किं बालकस्य समीपे एतत् न उक्तवान् भवान् किं करोति अहं ध्यानं करोमि भवान् कथं जानाति गुरुः उपदेशं दत्तवान् गुरुः उक्तवान् ध्यानं करोति अहं ध्यानं करोमि किमर्थं ध्यानं करोति इति पृष्टवान् महान् सन्तोषः भवति शान्तिः भवति अतः अहं प्रतिदिनं ध्यानं करोमि शान्त्यर्थम् अहं ध्यानं करोमि इति बालकः ऐक्यमन्त्रं भवति तदनन्तरं सूचना भवति चिन्तयतु।